भवती प्रार्थनाश्लोकं वदति वा? प्रार्थनाश्लोकः वदति वा? श्लोकम्? किमपि शेर् करोति वा महोदय? शेर् करोमि। अच्छा, मम पटलं दृश्यते वा? इदानीं आं दृश्यते। ॐ वक्रतुण्डमहाकाय महाकाय सूर्यकोटिसमप्रभा प्रभा निर्विघ्नं निर्विघ्नं कुरु मे कुरु मे देव देव सर्वकार्येषु सर्वकार्येषु सर्वदा सर्वदा सरस्वती नमस्तुभ्यं नमस्तुभ्यं वरदे वरदे कामरूपिणी कामरूपिणी विद्यारम्भं विद्यारम्भं करिष्यामि करिष्यामि सिद्धिर्भवतु मे सिद्धिर्भवतु मे सदा। सदा। गुरुर्ब्रह्मा गुरुर्ब्रह्मा गुरुर्विष्णुः देवो गुरुर्देवो महेश्वरः महेश्वरः गुरुः गुरुः साक्षात् साक्षात् परब्रह्म परब्रह्म तस्मै तस्मै श्री श्रीगुरवे गुरवे नमः। नमः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनीं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। धन्यवादः भगिनी, बहु उत्तमम्। अस्तु, गतवर्गे किं किं पठितवन्तः? पाठितवान्। सो चतुर्थी तृतीया विभक्ति अभ्यासं कृतवन्तः किल लास्ट् आम् वीक्? आम् आं महोदय। चतुर्थी आरभ्यते वा? आरब्धवान् वा? अहं विस्मृतवती। सः अहं चिन्तयामि सर्वम् एकवारं कृतवान् खलु, अनन्तरं पुनर्स्मरणमेव इदानीं भवति। केवलम् एक्ससैस् आम् आम् आम्। अहं चिन्तयामि तृतीया एव कृतवान् इति। अहं तु अस्तु अस्तु अस्तु, सम्यक्। अद्य अहं चतुर्थी विभक्त्याम् अभ्यासं करिष्यामः। अस्तु, प्रार्थनाश्लोकः पठति वा? रामाय रामभद्राय रामचन्द्राय वेधसे वेदसे रघुनाथाय गुणाय नाथाय सीतायाः पतये पतये नमः। नमः। विद्या विद्या विद्याविवादाय धा- विवादाय धनं मद मदया मादाय मदाय शक्तिः परेषां परेशं परे परेषां पीडनाय परपीडनाय कलस्य कलस्य साध्येः धोः साधोः साधोः विपरीतमेतत् विपरीतमेतद् ज्ञानाय ज्ञानाय दानाय दानाय च रक्ष रक्षणाय। विद्याविवादाय धनम् अधाय शक्तिः परेषां परपीडनाय खलस्य साधोः विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय। भवती प्रथमं श्लोकं ज्ञातवती इति मन्ये। आं महोदय, So तथा Ramaya, so can you see one common thing in both slokas? One common thing. आम् आय आय इति आगच्छन्ति, तत्तु सम्यक्, आय सम्यक्। सो विभक्तिः का? चतुर्थी विभक्ति। चतुर्थी। सो रामाय, सो नमः, यदा नमः इति उपपद विभक्तिः अस्ति चेत्, सो तस्य वाक्यस्य तस्य शब्दस्य ओके द रेसिपियंट उप चतुर्थी विभक्त्यां भवति। सो रामाय नमः, रामभद्राय नमः, रामचंद्राय नमः, वेदसे नमः, रघुनाथाय नमः, नाथाय नमः, सीतायाः पतये नमः। सो वै सीतायाः पति, सीतायाः इन् विच विभक्ति? सीतायाः षष्ठी विभक्ति वा? तत्र तत्र षष्ठी विभक्ति। सीतायाः कैन् बी पंचमी एकवचनं, षष्ठी एकवचनं अपि। So सीतायाः पतये, here so Rama is husband of Sita, so Sita's husband. So patihi इकारान्त पुल्लिंग, here patihi, pataye in chaturthi vibhakti, haraye.
पारये So pataye. So chaturthi vibhakti. So namaha. अस्तु Next one is very good sloka. Again, vivadaya, madhaya, parapidhanaya. So the jnanaya, danaya, rakshanaya. All are in chaturthi vibhakti ekavachanam. So vidya, vivadaya. Vivadaya means what? Argument. Always arguing. Vidya. So vidya. So knowledge or education is for only for argument. Dhanam madhaya. Dhanam madhaya means just wasting the money. Okay, on wrong things. Shaktihi paresham parapidanaya. So the power or the strength you got is to trouble others. These are qualities of who? Khalasya. Khalah ityukte bad person. You can say villain. So khalasya. So you have to see. You have to read like this. Khalasya vidya vivadaya. So khalasya is a dushtah. So dushtasya vidya, dushtasya jnanam vivadaya. Only argument. Okay. Kalasya dhanam madhaya. So dushtasya dhanam vittam madhaya. Just for no wasting money or doing wrong things. Kalasya shaktihi. Dushtasya shaktihi, the power. Paresham, others, anyasya, paresham, anyanam, parapidanaya. To trouble others, to hurt others, to harm others. Sadhoho. Sadhoho tatra. शब्दः कः? Can you find one विभक्तिः का? साधोः. गुरोः. बहु उत्तमम्. उकारान्त पुल्लिङ्गपदं. So गुरुः षष्ठी एकवचनं गुरोः. So साधुः षष्ठी एकवचनं साधोः. साधोः विपरीतम् एतत्. What's the meaning? विपरीतम् एतत्. विपरीतम् इत्युक्ते different, opposite. Etat. So all this, all opposite. So sadhoho vidya jnanaya, sadhoho dhanam danaya, sadhoga shaktihi rakshanaya. So all opposite. That's why it's viparitam etat jnanaya danaya cha rakshanaya. So kalasya vidya vivadaya, kalasya dhanam madaya, kalasya shaktihi paresham parapidanaya. So for sadhu ityukte sajjanaha, good people. Good people, sadhoho vidya jnanaya, sadhoho dhanam danaya, sadhoho shaktihi rakshanaya. So viparidam, opposite. That's what it says. Very beautiful shlokaha. And then all are vivadaya, madhaya, parapidanaya, and jnanaya, danaya, rakshanaya. All are in chaturthi vibhakti. Khalasya vibhakti ka? कलस्य षष्ठी विभक्ति. षष्ठी विभक्ति. बहु उत्तमम्. अस्तु, सुभाषितं. बहु सुन्दरं सुभाषितं. पठतु. परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्. बहु. See, परोपकाराय, all of this also in चतुर्थी विभक्ति. So फलन्ति वृक्षाः. किमर्थं फलन्ति वृक्षाः? परोपकाराय. So no tree eats its own fruit, correct? So it's always for us, for others, for animals or for us to eat. So vrikshaha palanti. Kimartham palanti? Paropakaraye, for others' benefit. Nadyah. So this all running. It's not using its own water. So nadyah vahanti. Kimartham? Paropakaraye, for others' benefit. We all use water, animals use water for various purposes. So gavaha duhanti. Gavaha is a gomata. So gavaha, cows, duhanti. It milks. For it doesn't drink milk. Only it feeds its young ones. Otherwise, we all use the milk. So paropakarai. So when all this like vrikshaha, nadi, ghayaha, when they all do paropakarai for others, what is I should do with the shariram? So paropakarartham idam shariram paropakarartham, for others, for helping others, for doing activities or actions or tasks for others. We don't do 100%, but at least we should try to do maximum as much as we can. That's why it's a paropakarartham idam shariram. This body is for helping others, for others. बहु. अस्तु, अद्यतनपाठः चतुर्थी विभक्त्याम् अभ्यासान् कुर्मः.
So you want to revise Chaturthi Vibhakti only the table, or is it okay to straight away go to Straight away Abhyasam? go, Mahoday. I have a sample sheet. Okay, very good, very good. Okay. So udaranaanugunam वाक्यानि रचयन्तु. So उदाहरणं तत्र अस्ति. So उपरि पितामहः शब्दः अस्ति. So पितामहः अनन्तरं जनकः, जननी, अग्रजा, अनुजः, पितामही. So पितामहः जनकाय प्रसादं ददाति. तथा वाक्यानां रचनं कुर्मः. अस्तु. So जनकः सर्वे सर्वस्थाने चतुर्थी विभक्ति एव भवति. जननी ईकारान्त स्त्रीलिङ्गपदम्. जनन्यै नद्यै प्रसादं ददाति. जननी ददाति. अग्रजायै प्रसादं ददाति. अग्रजा अकारान्त पुल्लिङ्गपदम्. अनुजाय प्रसादं ददाति. अनुजः पितामह्यै प्रसादं ददाति. पितामही पितामहाय प्रसादं ददाति. अग्रजा इत्युक्ते किम्? अग्रजा का? एल्डर सिस्टर. एल्डर सिस्टर. यंगर सिस्टर? अग्रजा अनुजा. अनुजः यंगर ब्रदर. अग्रजः एल्डर ब्रदर. वेरी गुड. सम्यक्. कोष्टके विद्यमानानां शब्दानां साहाय्येन वाक्यानि रचयन्तु. सो कोष्टकम् अस्ति तत्र. कोष्टके विद्यमानानां whatever the present there साहाय्येन वाक्यानि रचयन्तु. सो प्रथमपङ्क्ति अस्ति, मध्यमपङ्क्ति अस्ति, वामपङ्क्तिम् अस्ति, मध्यमपङ्क्तिम् अस्ति, दक्षिणपङ्क्तिम् अस्ति. स्वामी वामपङ्क्त्याम् अस्ति, सेवकाः मध्यमपङ्क्त्याम् अस्ति, वेतनं दक्षिणपङ्क्त्याम् अस्ति. स्वामी सेवकेभ्यः वेतनं ददाति. सर्वे चतुर्विभक्त्याम् एव भवति. सो सेवकेभ्यः. किमर्थं सेवकेभ्यः? सेवकाः बहुवचनम् अस्ति. बहुवचनं. सो प्रथम बहुवचनं, अकारान्त पुल्लिङ्ग प्रथम बहुवचनं. सो सेवकः, सेवकाः, सेवकेभ्यः चतुर्थी बहुवचनं. अन्यवाक्यं रचयन्तु. गृहिणी भिक्षुकेभ्यः अन्नं ददाति. सम्यक्. अधिकारी सैनिकेभ्यः पुरस्कारः ददाति. तत्र ट्विस्ट् अस्ति. पुरस्कारं ददाति. पुरस्कारः शब्दः अस्ति. तत्र वाक्ये कर्मपदं सदा द्वितीयाविभक्त्यां भवति. सो वेतनम् अन्नं किमर्थं तत्र परिवर्तनं नास्ति? नपुंसकलिङ्गं भवन्ति. बहु उत्तमं. वेतनम् अन्नं नपुंसकलिङ्गे भवति. पुरस्कारः पुल्लिङ्गे भवति. द्वितीयाविभक्त्यां पुरस्कारम् इति वदनीयम्. अस्तु, सम्यक्. प्रधानाचार्यः छात्रेभ्यः प्रमाणपत्रं ददाति. प्रधानाचार्य इत्युक्ते प्रिन्सिपल्. छात्रेभ्यः प्रमाणपत्रं ददाति. अन्यवाक्यमेव रचयितुं शक्नुमः. सेम् प्रधानाचार्यः. छात्राः यदि लिङ्गबहुवचनं चेत् छात्रेभ्यः. छात्राः श्रीलिङ्गबहुवचनमपि अस्ति. छात्रे छात्राः श्रीलिङ्गे अपि बहुवचनं. यदि वयं स्त्रीलिङ्गपदम् उपयोगं कुर्मः चेत् किं वदनीयं? छात्रेभ्यः पुल्लिङ्गे चतुर्थी बहुवचनं. स्त्रीलिङ्गे बहुवचनं, चतुर्थी बहुवचनं तदपि छात्रेभ्यः. सम्यक् वा?
आम् न छात्रा आकारान्त स्त्रीलिङ्ग वदतु। आकारान्त सीता रमा रमे रमाः, छात्रा रमां रमे रमाः, रमाभि ओ रमया रमाभ्यां रमाभिः, रमाभ्यः रमायै रमा रमा रमाभ्यः रमाभ्यः छात्राभ्यः। छात्राभ्यः आम् सो प्रधानाचार्यः छात्राभ्यः प्रमाणपत्रं ददाति, साधु एव। प्रधानाचार्यः छात्रेभ्यः प्रमाणपत्रं ददाति, साधु एव। Only few will have the same forms. आपणिकः आपणिकः गृहकेभ्यः ग्राहकेभ्यः वस्तूनि ददाति। ग्राहकाः इत्युक्ते किम्? ग्राहकाः बयर् कस्टमर्, पर्चेस् कस्टमर्। सो आपणिकः यः विक्रियं करोति सः आपणिकः, सो शॉपकीपर। ग्राहकः इस् कस्टमर्। बहु उत्तमम्। कोष्ठके विद्यमानानां शब्दानां साहाय्येन वाक्यं रचयन्तु। ओके, दिस् वी आर् डन् नो। ओके, क्षम्यताम्। उदाहरणानुगुणं चतुर्विभक्तिरूपैः रिक्तस्थानानि पूरयतु। सो सारथिः इकारान्त पुल्लिङ्गपदं, सारथये, सारथिभ्यां, सारथिभ्यः। सेनापतिः सेनापतये, सेनापतिभ्यां, सेनापतिभ्यः। प्रतिनिधिः प्रतिनिधये, प्रतिनिधिभ्यां, प्रतिनिधिभ्यः। वटुः वटवे, वटुभ्यां, वटुभ्यः। शत्रुः शत्रवे, शत्रुभ्यां, शत्रुभ्यः। दस्युवे, दस्युभ्यां, दस्युभ्यः। एकनिमिषं, दस्युः इत्युक्ते किम्? दस्युः राबर्, बैण्डिट्, दुष्टः। दस्यवे, दस्युभ्यां, दस्युभ्यः। पिता पितृभ्यां, पितृभ्यः। दस्यु इत्युक्ते किं महोदय? दस्यु इत्युक्ते राबर्, बैण्डिट्, बैड् पर्सन्, दुष्टः। अस्तु। पिता शब्दः अन्तः कः? ऋकारान्त शब्दः। ऋकारान्तः, सम्यक्। पिता पितृभ्यां, पितृभ्यः। नेता नेत्रे, नेतृभ्यां, नेतृभ्यः। नेतृशब्दः, अधिवक्ता, अधिवक्त्रे वा? शब्दः वक्तृ, तत्र किक् अस्ति। अधिवक्ते, नेत्रे, त्रात्रे, अधिवक्त्रे, अधिवक्त्रे, अधिवक्तृभ्यां, अधिवक्तृभ्यः। सो अधिवैक् आयाति। अधिवक्ते, अधिवक्तृभ्याम्, अधिवक्तृभ्यः। भूमिः, भूम्यै, भूमये अथवा भूमिभ्यां, भूमिभ्यः। सन्ततिः, सन्तत्यै, सन्तत्ये, सन्तत्यै और सन्ततये, सन्ततिभ्यां, सन्ततिभ्यः। सन्ततिभ्यः, सम्यक्। करोतु। मूर्तिः, मूर्त्यै, मूर्तये, न मूर्त्यै, मूर्तये, मूर्त्यै अथवा मूर्तये, मूर्तिभ्यां, मूर्तिभ्यः। तनुः, तन्वै, तनवे, तनुभ्यः। तनुभ्यः, तनुभ्यः।
तनुः दे लिङ्गं किम्? तनुः उकारान्त स्त्रीलिङ्गपदं वा? स्त्रीलिङ्गं, सम्यक्. So when you say tanvai, tanave, so स्त्रीलिङ्गं. धेनुः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः धेनुभ्यः. रज्जुः रज्जु रज्ज्वै रज्जवे रज्जुभ्यां रज्जुवै रज्जवे रज्जुभ्यां रज्जुभ्यः रज्जुभ्यः. सम्यक्. माता. माता माता. सो विकारान्त स्त्रीलिङ्गपदं. विकारान्त पिता शब्दवत् almost similar. पित् मात्रे मात्रे मातृभ्यां मातृभ्यः मातृभ्यः. सम्यक्. दधि दधि दध्ने दधिभ्यां दधिभ्यः दधिभ्यः. लिङ्गं किम्? दधि दधि नपुंसकलिङ्गम्. ओ इकारान्त नपुंसकलिङ्गं वा? अस्तु. वारि वारि वार्ने वारि वारिभ्यां वा? वारि वार्ने वा? वार्नि वारि वारि वारिने वारि वारिणी वारिणी वारिणीं वारिणी वारिणी वारिणा. एकनिमिषं पश्यामि. वारि वारि अत्र अस्ति. वारिणे. वारि इत्युक्ते किम्? वारि न जानामि महोदय. जलं, पानि, वाटर्. जलम्. अस्तु. वारिणे वारिभ्यां वारिभिः वारिभ्यः वारिभ्यः. सम्यक्. मधु मधुने मधुभ्यां मधुभ्यः मधुभ्यः. वस्तु वस्तुने वस्तुभ्यः. उत्तमम्. आवरणे विद्यमानस्य शब्दस्य चतुर्थविभक्तिरूपेण रिक्तस्थानानि पूरयन्तु. सो चतुर्थविभक्तिरूपेण विभक्तिः का? किं रूपेण? रूपेण. when you say रूपेण, आवरणे ब्राकेट्स्. रामेण तृतीया तृतीया एकवचनं. सो लिङ्गं किम्? रूपं नपुंसकलिङ्गं. नपुंसकलिङ्गं. सम्यक्. रूपेण नपुंसकलिङ्गं. सो तृतीया विभक्ति. रूपेण चतुर्थरूपेण वित् चतुर्थविभक्ति रिक्तस्थानानि. सो द fill up the blanks with चतुर्थविभक्ति. सो आवरणे विद्यमान शब्दस्य चतुर्थविभक्ति. ओके. माता पुत्राभ्यां पुत्राभ्यां खाद्यं ददाति. करोतु, अग्रे करोतु. स्वामी प्रतिनिधि द्विवचनं करणीयं वा इदानीं? सो वाट् एवर् इस् गिवन् द ब्राकेट्, सेम् वचनं सेम् लिङ्गम्. अस्तु. प्रतिनिधि इकारान्त द्विवचनम् एव. प्रतिनिधिः प्रतिनिधि प्रतिनिधयः. द्विवचनं. प्रतिनिधिभ्यां धनं यच्छति. स्वामी प्रतिनिधिभ्यां धनं यच्छति. यच्छति इत्युक्ते asks or gives. धनं यच्छति. ask is not. यच्छति again ददाति. समानेव. ददाति. यच्छति ददाति. सः मित्रे उपायनानि ददाति. मित्रे सः मितृभ्यां उपायनानि ददाति. सो मित्रे द्विवचनम्. ओके. मित्राभ्यां मित्रेभ्यः किल. अस्तु. सो मित्राभ्यां. अस्तु महोदय.
फलशब्दः नपुंसकलिङ्गम् अण्ड् पुल्लिङ्गशब्दवती एव तृतीया आरभ्य तृतीया प्रवृत्तिः सप्तमी पर्यन्तं विभक्तीनां रूपाणि समानमेव पुल्लिङ्गे नपुंसकलिङ्गे अकारान्त सो मित्राय मित्राभ्यां रामाय रामाभ्यां रामेभ्यः मित्राय मित्राभ्यां मित्रेभ्यः सः मित्राभ्याम् उपायनानि ददाति उपायनम् इत्युक्ते किम् उपायनं हेल्प् वा न पारितोषिकं जानाति वा पारितोषिकं भवत्याः चिन्तयतु भवत्याः अद्य जन्मदिनम् अहं भवत्याः गृहम् आगच्छामि उपायनं ददामि गिफ्ट् पारितोषिकं गिफ्ट् उपायनानि ददाति अनुजा बन्धु मधुरं यच्छति धेनु नास्ति बन्धुः गुरुः गुरु गुरवः बन्धुः बन्धु बन्धवः सो बन्धु द्विवचनं बन्धुभ्यां सम्यक् सो गुरवे गुरुभ्यां गुरुभ्यः सो बन्धवे बन्धुभ्यां बन्धुभ्यः सो अनुजा बन्धुभ्यां मधुरं यच्छति अध्यक्षकः नर्तक्यौ नर्तकी नर्तकीभ्यां सम्यक् सो नर्तकी नर्तक्यौ नर्तक्यः सो तत्र द्विवचने अस्ति सो नर्तक्यै नर्तकीभ्यां नर्तकीभ्यः सो अध्यक्षः नर्तकीभ्यां पुरस्कारं ददाति अहं भ्रातरौ पितरौ समानं भवति पिता भ्रातरौ भ्रातृभ्यां सम्यक् वस्त्राणि यच्छामि भ्रातृभ्याम् एकवचनं किम् एकवचनं भ्रात्रे पित्रे मात्रे भ्रात्रे भ्रातृभ्यां भ्रातृभ्यः पित्रे पितृभ्यां पितृभ्यः मात्रे मातृभ्यां मातृभ्यः सम्यक् अधिकारी सेविके रूप्यकाणि ददाति सेविके स्त्रीलिङ्गपदं सेविकाभ्यां रूप्यकाणि ददाति अग्रजः धेनुभ्यां तृणानि यच्छति तृणानि इत्युक्ते किं तृणम् इत्युक्ते किं ग्रास् बहु उत्तमं भवान् कार्यकर्ताभ्यां मोदकानि ददाति शब्दः कः कार्यकर्तारौ शब्दः कः प्रातिपदिकं किम् कार्यकर्ता भवति वा न सो ओके भ्रातरौ शब्दः प्रातिपदिकं किम् अन्तः कः शब्दस्य अन्तः कः ऋकारान्तः प्रातिपदिकं भ्रातरौ शब्दस्य प्रातिपदिकं भ्रातृ पितृ नेतृ मातृ सो कार्यकर्तारौ कार्यकर्तृ सो भ्रातृ चतुर्थी द्विवचने भ्रातृभ्यां कार्यकर्तृभ्यां सो कार्यकर्त्रे कार्यकर्तृभ्यां कार्यकर्तृभ्यः
So if you find the word Pratipadikam, it's easy. Ah. You cannot go with Karyakartaro, Karyakartabhyam or something like that. So, avatu, vakyam avatu. Bhavan. Bhavan कार्यकर्तृभ्यां मोदकानि ददाति. Dati, samyak. Putraha. पुत्रः मातरौ मातृभ्यां Matru shabdah, matrubhyam. फलानि यच्छति. Yachati. Bahuttam. Avarne vidyamana sabdasya same thing. Balaha rudanti. Tebhyah. Avarne eti asti. Tebhyah chakaleham yachantu. So sarve shabdah avarne yani santi tani sarvanama shabdah. बालिकाः जयं प्राप्तवत्यः. तस्यै पारितोषिकं दत्तवन्तः. अस्तु अस्तु तिष्ठतु. सो प्रथमे वाक्ये बालाः रुदन्ति. ओके, बालाः बहुवचने अस्ति. बालाः रुदन्ति. बाय्स् आर् क्रैङ्ग्. चाकलेहं यच्छन्तु. Give chocolate because they are crying. Give chocolate. To whom? तेभ्यः. तेभ्यः बहुवचने अस्ति. बालाः बहुवचने अस्ति. तेभ्यः should be in बहुवचनम्. अत्र द्वितीये वाक्ये बालिकाः जयं. सो बालिकाः स्त्रीलिङ्गपदम्. सो सा ते ताः. ताभ्यः पारितोषिकं दत्तवन्तः. ताभ्यः पारितोषिकं दत्तवन्तः. सम्यक्. किमर्थं? तदपि बहुवचने अस्ति. न, किमर्थं? ताः जयं प्राप्तवत्यः. ताः जयं प्राप्तवत्यः. अतः ताभ्यः पारितोषिकं दत्तवन्तः. कार्यकर्तारौ श्रान्तौ स्तः. कार्यकर्तारौ लिङ्गं किं? ऋकारान्त लिङ्गं पुल्लिङ्गं. तत्र ऋकारान्तः वा आवश्यकं नास्ति. किमर्थं? वि आर् यूसिङ्ग् सर्वनामशब्दः. वि आर् यूसिङ्ग् सर्वनामशब्दः. अस्तु अस्तु. कार्यकर्तारौ पुल्लिङ्गपदं. सो सः तौ ते. सः तौ ते तं तौ तान् तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः. सो ताभ्यां पानकं दद्मः. That is दद्मः. When you say like this, it is id, half of id, half of ma. So दद्मः. Okay, so abhyam panakam dadmah. किमर्थं पानकं दद्मः? ददनीयं. किमर्थं? श्रान्तौ सः. श्रान्तौ इत्युक्ते टायर्ड् भवति. They are tired. कार्यकर्ता, all the workers are tired. All the workers, 2 workers, द्विवचनम्, are tired. So ताभ्यां पानकं दद्मः. दद्मः, can you say who is going to give? कर्ता कः तत्र? महा इति भवति. अहमेव खलु. ददामि. अहं ददामि. वयं दद्मः. बहुवचने अस्ति. कार्यकर्तारौ श्रान्तौ स्तः. सो तत्र वयम् or अहं whatever is अध्याहृतम्, is indirect, implied. So no need to specifically mention. वयं दद्मः. कस्मै or काभ्याम or केभ्यः तौ ताभ्यां पानकं दद्मः. ताभ्यां पानकम्. Okay. Sorry, I will ask because I want to make you think. That's how you remember. If I just we do, you will just and then you to go off. Then you will start thinking. Once you start thinking, then you will remember where to link. That's how I learn.
Helpful, Mahoday. I never thought about that. So correct only. Yeah, I never even thought I should think like that. So that yeah. Dhanyawad, See, Mahoday. all this Yachantu, Dattavantah, Yachantu, all this are in no Pratama Purusha. Ah, Pratham Purusha. Immediately there will be some Uttam Purusha. Very rarely Madhyam Purusha will mm, be there. So mm, you should actually pick that once. mm. Astu, Mahoday. अस्तु संस्कृतभारती सेवां करोति Mm. डैश् सहकारं यच्छन्तु सहकार सा सहकारम् इत्युक्ते सः हेल्प् आर् सम् सपोर्ट् संस्कृतभारती तस्यै सा सा ते ताः सो आम् तत् शब्दः स्त्रीलिङ्गपदं सो सा पदस्य एकवचने चतुर्विभक्ति एकवचने तस्यै तस्यै ताभ्यां तस्यै सहकारं यच्छन्तु कस्यै संस्कृतभारत्यै संस्कृतभारत्यै Mm. संस्कृतभारती कस्यै इफ् यु से तस्यै कस्यै संस्कृतभारत्यै सहकारं यच्छन्तु के यच्छन्तु भवान् यच्छन्तु इति भवन्तः यच्छन्तु यच्छन्तु भवन्तः नौ यु सॉट टु सी सो बहुवचने अस्ति से भवान् यच्छतु भवन्तः संस्कृतभारत्यै अथवा तस्यै सहकारं यच्छन्तु यच्छन्तु लकारः कः यच्छन्तु ओहो अहं तु तत् कष्टमेव महोदय अहं स्मरणे न भवति यच्छतु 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 वदतु यच्छतु तदपि अहं लकाररूपं नामं न जानामि इदानीं प्रेसेण्ट् इति जानामि खलु लैक् तत् ओके what are the lakara what are lakaras there are 5 lakaras we learned in sasyam so far right I didn't revise what are that lakara lat so pratamam vartamana kalah what is vartamana kalah lat lakarah lat lakarah bhutakalah lang lakarah bhavishyat kalah glit lakarah okay and then प्रार्थना अथवा आज्ञा लोट लकारः लोट and then विधिलिंग लकारः it's like kind of a rule or something विधिलिंग so यच्छन्तु comes under लोट लकारः भवती सम्यक् उक्तवती लोट लकारः पठतु कृपया पठतु किमपि उक्तवती अवगत्य न उक्तवती स्मरणे अस्ति भवत्याः बुद्धेः अस्ति अतः बहिः आगच्छति धन्यवादः महोदय अहं चिन्तयन् अस्मि तत् एकं श्लोकम् अस्ति महोदय अपि पाठितवान् अन्य किमपि समये एक्साम् भवति खलु तत् पूर्वं गत्वा पश्यामि इति अहं चिन्तयन् अस्मि सम्यक् अस्तु अस्तु अग्रे अनुजः रुग्णः अस्ति अनुजः रुग्णः अस्ति तस्यै स्त्रीलिङ्गे तस्मै औषधं ददामि अहं ददामि कः ददति अहं ददामि कस्यै ददामि तस्यै ददामि कस्यै अनुजै वा अनुजः अनुजाय ददामि so if I put your twist a question you should get the right one अनुजाय औषधं ददामि सम्यक् एका एव लेखनी अस्ति डैश् का ददानि कस्यै ददानि सम्यक् एका एव लेखनी अस्ति कस्यै ददानि कस्यै वा कस्मै वा एका एव लेखनी अस्ति लेखनी स्त्रीलिङ्गपदं कस्यै एव भवति कस्यै साधु उत्तरं but the explanation साधु नास्ति का आवरणे का अस्ति so you have to say का किं शब्दः स्त्रीलिङ्गे अस्ति का के काः कां के काः so कया काभ्यां काभिः कस्यै काभ्यां काभ्यः so का so कस्यै साधु एव
उत्तरं कस्यै ददानि ददानि वदतु लकारः कः पुरुषः प्रथमं पुरुषः वदतु let us see you find the purushah which purusha is this in ददानि इति अहं चिन्तयामि उत्तमपुरुषः अहमेव चिन्तयन् अस्मि खलु कः उत्तमपुरुषः सम्यक् बहु उत्तमम् इदानीं वदतु लकारः सो उपरि ददामि अस्ति ददामि वर्तमानकालः लट् लकारे अस्ति लट् लकारः उत्तमपुरुषः एकवचनं ददानि उत्तमपुरुषः एकवचनं लोट् लकारः यच्छन्तु युसान यच्छन्तु प्रथमपुरुषः बहुवचनं यच्छतु यच्छतां यच्छन्तु सेम् वे ददानि इस् उत्तमपुरुषः एकवचनं लोट् लकारः ददानि ददाव ददाम ददतु ददतां ददातु धातुः विशेषक्रियापदं विशेषरूपं सो ददातु ददाति ददातु ददतां ददतु ददतं ददत ददानि अहं ददानि ददानि ददाव ददाम अस्तु एका किमर्थं स्त्रीलिङ्गे अस्ति एका लेखनी पुल्लिङ्ग स्त्रीलिङ्गपदम् इदानीमेव एका ओके यदा तत्र छात्रः अस्ति छात्रः एकः छात्रः भवति पुस्तकम् अस्ति चेत् पुस्तकं तत् एकं पुस्तकम् एकम् अस्तु सम्यक् सो यु नो रैट् फ्रम् एक वन आर प्रभृतिः चत्वारः पर्यन्तं त्रिषु लिङ्गेषु भवति यु नो द फॉर्म्स् एकः पुल्लिङ्गरूपाणि वदतु पूर्वं वा 1 to 4 1 to 4 only we have all the three lingas right ekam only you say for example ramah ramam ramena ramaya like that ekah only number ekah what is the dvachanam for ekah not number 2 for number 2 in pullingam ekah is 1 so ekah balakah okay ekah balakah there are 2 boys how will you say dvau balakau dvau balakau there are 3 boys how will you say trayah balakah trayah balakaah 4 boys चत्वारः बालकाः सो एकः द्वौ त्रयः चत्वारः स्त्रीलिङ्गरूपाणि किं कानि एका बालिका द्वे बालिके त्रयः बालिकाः त्रयः पुल्लिङ्गे तिस्रः अस्तु तिस्रः so for 4 चतस्रः so एकः द्वौ त्रयः चत्वारः पुल्लिङ्गे स्त्रीलिङ्गे एका द्वे तिस्रः चतस्रः नपुंसकलिङ्गे एकं द्वे त्रीणि चत्वारि कृपया स्मरतु अस्तु सर्वे सेवां कर्तुम् इच्छन्ति डैश ते अवसरं कल्पयामः तेभ्यः अवसरं कल्पयामः सर्वे सेवां कर्तुम् इच्छन्ति तेभ्यां वा केभ्यः किं शब्दं किमर्थं ते तत्र ते दत्तं सो ते पदस्य चतुर्थी विभक्तिरूपं किम्
तेभ्यः खलु तेभ्यः किमर्थं बहुवचनं किमर्थं द्विवचनं न सा ते ताः ते द्विवचने अपि अस्ति किल किमर्थं चेत् इच्छन्ति इति वदति बहु उत्तमं that's what you are thinking now you got it so सर्वे इच्छन्ति so they should be in bahuvachanam pullingam there is a possibility they can be dvivachanam strilingam also that's how you have to link so ichanti ke ichanti sarve ichanti sarve kim ichanti सर्वे सेवां कर्तुम् इच्छन्ति इच्छन्ति so तेभ्यः अवसरं कल्पयामः पुरुषः कः वचनं किम् वयं कल्पयामः वयं कल्पयामः so सर्वे सेवां कर्तुम् इच्छन्ति everyone is ready to want to do some service so we have to give them opportunity अत्र बहूनि पुस्तकानि सन्ति डैश काः दद्मः काः first you have to find the lingam no first you have to find the lingam vachanam you know which you can find first lingam say kaah which vachanam sorry lingam kim लिङ्गं पुस्तकानि विषये वद्मः इदानीं नपुंसकलिङ्गं भवति no you don't you get mix or confused pustakani bahuni that is different this question is whom so atra bahuni pustakani santi okay we have lot of books to whom you have to give so that whom and pustakani there's no connection connection will come when you give so this is kaah you have to find kaah shabdah kah kim shabdah strilinga kim shabdah ka ke kaah so that's kaah is strilinga bahuvachanam now you have to find strilinga bahuvachanam chaturthi vibhakti what is chaturthi vibhakti bahuvachanam काभ्यः कस्यै काभ्यां काभ्यः काभ्यः दद्मः ओके के ददाति ये के ददति हु इज गिविंग दद्मः अहं वयं अस्तु वयं ददामि वयं दद्मः अहं ददामि वयं दद्मः सो अत्र बहूनि पुस्तकानि सन्ति वयं काभ्यः आस्किंग क्वेश्चन वयं काभ्यः दद्मः एक्चुअली whom to give महोदय कः के आगच्छति चेत् कः कौके इति भवति खलु कः कौके केभ्यः अस्तु तत्समये एव केभ्यः दिस इज का के काः काम के काः कया काभ्यां काभिः कस्यै काभ्यां काभ्यः तो काभ्यः दद्मः अस्तु it should be I think question mark I don't know why they put this answer nasu सेवकः अस्ति चित्रकारः आवरणे चित्रशब्दः आवरणे तानां शब्दस्य चतुर्थी भवति रचनीयं सो सेवकः फलकम् आनयति for whom चित्रकाराय फलकम् आनयति अग्रे करोतु सेवकः भवते अस्ति पुष्पाणि भवते भवते भवान् भवन्तौ भवन्तः भवन्तौ भवन्तं भवन्तौ भवतः भवता भवद्भ्यां भवद्भिः भवते भवद्भ्यां भवद्भ्यः सम्यक् भवते सेवकः भवते पुष्पाणि आनयति सेवकः पत्न्यै
पत्न्यै मिष्टान्नम् आनयति। इष्टान्नम् सेवकः त्वं त्वं इत्युक्ते सर्वनामशब्दः तुभ्यं अल्पाहारम् आनयति। अन्तः कः शब्दस्य अन्तः कः शब्दः कः त्वं त्वं शब्दः प्रातिपदिकम् युष्मद् शब्दः उत्तमं युष्मद् शब्दः युष्मद् सो तुभ्यं सो द्वितीय चतुर्थी षष्ठी there are two forms are there तुभ्यं ते you can use both here सेवकः ते अल्पाहारम् आनयति सेवकः तुभ्यं अल्पाहारम् आनयति द्वयोः समानमेव साधु एव so why because there are some for example त्वं युवां यूयं त्वां वा युवां वौ युवां वौ युष्मान् वः so there are two are there so त्वं so तुभ्यं अल्पाहारम् आनयति ते अल्पाहारं so te how you say namaste you know what namaste that is namah te I'm saluting you namah te that is namas so saraswati namastubhyam saraswati namah saraswati tubhyam namah that's why namastubhyam that is sandhi namah tubhyam becomes namastubhyam namah te namaste that's why we say namaste namaste everyone says there are two words namah te chaturthi vibhakti because namah upapad vibhakti wherever is there it should be chaturthi vibhakti so namah te namaste namastubhyam namah tubhyam so you can use both any of them astu sevakah bhavati भवति भवत्यै कागदानि आनयति सेवकः तस्यै आभूषणानि आनयति कागदानि इत्युक्ते किं कागदानि पेपर्स् कागदानि सेवकः मह्यं तक्रम् आनयति तक्रम् इत्युक्ते तक्रं मोर् लैक् बटर् बटर् मिल्क् बटर् मिल्क् नास्ति तक्रं वासवसनं बटर् बटर् मिल्क् आल्सो यू कैन से करेक्ट अहम् इस् मह्यम् अस्तु युवकः कार्यालयाय सङ्गणकं क्रीणाति सेवकः भवन्तः भवद्भ्यः भवद्भिः भवते भवद्भ्यां भवद्भिः बिकॉज इट्स नॉट भवद्भ्यः एक निमिषं चेक करोमि भवद्भिः तृतीया विभक्ति खलु भवत् शब्दः एक निमिषं okay because this is a different form भवान् भवद्भ्यः भवद्भिः सम्यक् you are right भवद्भिः तृतीया बहुवचनं भवद्भ्यः भवते भवद्भ्यां भवद्भ्यः अस्तु युवकः एषः स्यूतं क्रीणाति एषः युवकः एषः एव what is for सः सः तस्मै एषः एतस्मै some simple you have to add एतस्मै स्यूतं क्रीणाति युवकः सा तस्यै घटीं क्रीणाति युवकः का लेखनीं क्रीणाति
कस्यै लेखनीं क्रीणाति क्रीणाति सर्वे सेवकः सर्वे सर्वेभ्यः सर्वेभ्यं वा सर्वेभ्यः सर्वेभ्यः पुस्तकानि पुस्तकानि क्रीणाति क्रीणाति गृहं सेवकः गृहं गृहाय वस्तूनि क्रीणाति क्रीणाति when you do all other lingam you coming back you are getting doubt गृहाय अस्तु अस्तु पदयं पठतु very important नमः नमः इति शब्दस्य योगः यत्र तस्य शब्दस्य चतुर्थी विभक्तिः भवति नमः इति शब्दस्य योगः यत्र योगः where it joins तस्य शब्दस्य चतुर्थी विभक्तिः भवति यथा शिवाय नमः सरस्वत्यै नमः लक्ष्म्यै नमः विष्णवे नमः द्वितीयं सीतायै नमः विशेषः नमस्करोमि इति क्रियापदस्य प्रयोगसन्दर्भे द्वितीयविभक्तेः प्रयोगः करणीयः so नमस्करोमि you should not say नमः is there but when is karomi is joined it becomes क्रियापदम so when नमस्करोमि then द्वितीयविभक्तेः प्रयोगः शिक्षकं नमस्करोमि अहं रामं देवं नमस्करोमि रोचते इत्यस्य प्रयोगे यस्मै रोचते तस्य चतुर्थी विभक्तिः भवति विशेषः यत् रोचते तस्य तु प्रथमा विभक्तिः एव the one what you like that will be in prathama vibhakti but the one who likes it that will be in chaturthi vibhakti see yat rochate tasya tu prathama vibhakti eva tat object na bhavati va dvitiya na bhavati astu krudyati getting anger kupyati सूयति असूयति ईर्ष्यति दृश्यति असूयति is again like you are jealous ईर्ष्यति also jealous kind of दृश्यति is hating someone इत्येतेषां प्रयोगः यत्र क्रियते तत्र क्रोधादीनां पात्रस्य चतुर्थीविभक्तिः भवति the one who is getting that so that will be in chaturthi vibhakti so ravanah ramaya krudyati so rama is getting the anger of ravana from ravana so ravanah ramaya krudyati so ravanah ramaya dukhyati ravanah ramaya ईर्ष्यति ravanah ramaya asuyati ईर्ष्यति इत्युक्ते किम् उक्तवान् ईर्ष्यति also same jealous thing okay some bad quality astu ईर्ष्य grudge you can say grudge also you can say asuyati is jealousy but ईर्ष्यति is jealousy but it's also grudge you have grudge on someone उदाहरणानुगुणं रिक्तस्थानानि पूरयन्तु सैनिकाः किमर्थम् उद्योगं कुर्वन्ति सैनिकाः देशरक्षणम् आवरणे दत्तं देशरक्षणाय उद्योगं कुर्वन्ति छात्राः किमर्थं विद्यालयं गच्छन्ति अध्ययनं छात्राः अध्ययनाय विद्यालयं गच्छन्ति जनाः किमर्थं भोजनं कुर्वन्ति जीवनाय भोजनं कुर्वन्ति जीवनाय you can also जीवनार्थम also is correct जीवनाय जीवनार्थं भोजनं पर्यटकाः किमर्थं भारतम् आगच्छन्ति ज्ञानार्जनाय आगच्छन्ति भारतम् आगच्छन्ति
सर्वे किमर्थं योगासनं कुर्वन्ति? स्वास्थ्यवर्धनम्। सर्वे स्वास्थ्यवर्धनाय योगासनं योगासनं कुर्वन्ति. स्वास्थ्यवर्धनम् इत्युक्ते हेल्त्, इम्प्रूव्ड् हेल्त्. टु इम्प्रूव् हेल्त्. सो स्वास्थ्यवर्धनं वर्धनाय स्वास्थ्यवर्धनार्थम् अपि सम्यक्. भारतीयाः पर्यटिकाः इत्युक्ते किं महोदय? पर्यटकः इत्युक्ते यात्रः ट्रावेलर्स् यात्रः. अस्तु. भारतीयाः किमर्थं प्रार्थनां कुर्वन्ति? मानवकल्याणम्. भारतीयाः मानवकल्याणाय प्रार्थनां कुर्वन्ति. मानवकल्याणम् इत्युक्ते फार् द वेल्बीयिङ्ग् आफ् द वर्ल्ड्. welfare of the people or the world. सम्यक्. वैज्ञानिकाः किमर्थं विदेशं गच्छन्ति? अनुसन्धानाय विदेशं गच्छन्ति. अर्थः कः वाक्यस्य? अहं न जानामि. वैज्ञानिकाः तु सैन्टिस्ट्. किमर्थं विदेशं गच्छन्ति? Why people are going to US and all? अनुसन्धाने धनं प्राप्नाय. सम्यक्. अनुसन्धानं. So to get more money, wealth, prosperity, improve the profit. बालाः किमर्थं क्रीडाङ्गणं गच्छन्ति? बालाः क्रीडनाय क्रीडाङ्गणं गच्छन्ति. वयं किमर्थं मन्दिरं गच्छामः? वयम् अर्चनाय मन्दिरं गच्छामः. अर्चनाय. पाचकः किमर्थं पाकशालायाम् अस्ति? पाचकः भोजननिर्माणाय पाकशालायाम् अस्ति. पाकशालायां विभक्तिः का तत्र शब्दस्य? पाकशालायां लिङ्गं किम्? पाकशाला स्त्रीलिङ्गपदं. सम्यक्. तदपि चतुर्थी विभक्ति वा okay, let me ask you, पाचकः कुत्र अस्ति? पाकशालायाम् अस्ति. so कुत्र इत्युक्ते स्थानं, अधिकरणं. so सप्तमी. in not on among saptami. You remember all the karakas? Mahodaya. So this is adhikaranam. Kutra asti? Pakashalayam asti. If it is pullinga padam saptami, for example, if it is pakashale asti. Vidyalayah. Vidyalaye asti. Vidyalaye asti. Samyak. सर्वे किमर्थं तत्र समवेताः सन्ति? सर्वे अवलोकनाय तत्र सन्ति. समवेताः सन्ति. अवलोकनं क्षम्यताम्, अर्थं न अवगतं महोदय. सर्वे अवलोकनाय तत्र समवेताः सन्ति. सो अवलोकनम् इत्युक्ते watch, observe or something you can say. Tatra samavetaah. So samaveta shabdam, so have you heard anywhere, learned anywhere? Samaveta in the Bhagavad Gita. बहु उत्तमम्. श्लोकः कः? प्रथमश्लोकः. धृतराष्ट्रवाच कुरुक्षेत्रे समवेता युत्सवः मामकाश्च पाण्डवाश्चैव किमकुर्वत Sanjaya. So Dhritarashtrah uktavan uvacha. He says samaveta actually. So that is a visarga will lopaha, visarga se lopaha. Samaveta yutsavaha. So samaveta means they are lined up in a row or in a proper way. So that's why he says sarve kimartam tatra samavetaha santi. Why are they all lined up or something? They want to watch or observe something. Avalokanam. बहु उत्तमम्. उदाहरणानुगुणं रिक्तस्थानानि पूरयन्तु. सो कवि अस्ति, आवरणे कविः शब्दः दत्तम्. कवये नमः. कवये. सो
बहुवचनम् उपयोगं करणीयं नमः सर्वे रचनीयम् अतिथिः अतिथये नमः अतिथये नमः महोदयः महोदये नमः महोदये वा अतिथिः you have to see the antah इकारान्तः महोदयः अकारान्तः महोदय you are telling all complex one easy one no akaranta ramaya mahodayaya महोदयाय नमः simple akaranta pullinga padam mahodayaya guruhu तु गुरवे नमः सरस्वत्यै नमः जन्मभूमिः इकारान्त भवति वा at the start we practice this word bhumihi there are two words bhumyai bhumaye remember before the Chaturthi table fill up the blanks you did know bhumihi bhumyai bhumaye murtihi murtyai murtaye so janma bhumyai namaha janma bhumaye namaha you forgot I forgot mahodaya that time it was more like okay look at the first one and copy and do mahodaya see bhumihi bhumyai bhumaye at least there are two no you should okay there are two then that's how you have to catch astu no by practice will come no you're doing good astu agre भवान् तु भवते नमः धेनुः धेनवे at last there are two they also धेनवे नमः both शारदायै नमः सम्यक् कुलपतिः कुलपतिः गणपति how you say गणपति नमः कुलपतये नमः गणपतिः गणपतये नमः हरिः हरये नमः कुलपतये नमः माता मात्रे नमः उत्तमम् कोष्टकाधारेण उदाहरणानुगुणं वाक्यानि लिखन्तु so रोचते बालकः मधुरं रोचते बालकाय मधुरं रोचते गजः इक्षुदण्डं रोचते सम्यक् गजाय इक्षुदण्डं रोचते इक्षुदण्डं वा इक्षुदण्डाः तत्र नियमः कः विशेषः प्रथमाविभक्तिमध्ये वयं चर्चां कृतवन्तः अस्तु यत् रोचते तस्य तु प्रथमविभक्तिः एव यत् रोचते तत्र गजः यत् रोचते गजः यः रोचते इक्षुदण्डः रोचते गजाय इक्षुदण्डः रोचते भगिन्यै नद्यै भगिन्यै चित्रं रोचते चित्रं मधुरं नपुंसकलिङ्गं सो प्रथमा विभक्ति वा द्वितीया विभक्ति वा भिन्नः नास्ति भेदः नास्ति अम्बिकायै सङ्गीतं रोचते
सम्यक् कार्यकर्ता कार्यकर्ता कार्यकर्त्रे उत्तमम् कार्यं कार्यं रोचते रोचते मुनिः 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 हरिः हरयः हरये हरिः हरयः हरये मुनये आश्रमः आश्रमः रोचते रोचते त्वं तुभ्यं कदलीफलं कदलीफलं रोचते कदलीफलम् इत्युक्ते बनाना बनाना सम्यक् शिशुः शिशुः उकारान्त गुरुः शिशवे क्रीडा रोचते अहं शास्त्रम् मह्यं शास्त्रं रोचते मह्यम् also there are two forms मह्यं मे you know right मह्यं मे okay so अहं शब्दः कः प्रातिपदिकम् अस्मद् शब्दः अस्मद् सन्ततिः संस्कृतिः सन्तत्यै संस्कृतिः रूपद्वयमस्ति भूमिः इव सन्ततिः रूपद्वयमस्ति सन्तत्यै सन्ततये अस्तु महोदय सन्तत्यै सन्ततये संस्कृतिः रोचते वयं संस्कृतम् अस्मभ्यं वा अस्मभ्यं संस्कृतं रोचते मह्यं मे अवाभ्यं नौ अस्मभ्यं नः you can use नः also संस्कृतं रोचते सम्यक् बहु उत्तमं भगिनि अस्तु कथा पठामः कथा पठतु उष्ट्रयाः प्रश्नाः काश्चन उष्ट्री इत्युक्ते स्त्री उष्ट्रः camel female camel स्त्रीलिङ्गपदं सम्यक् so that's why उष्ट्रयाः विभक्तिः का तत्र उष्ट्रयाः षष्ठी विभक्ति खलु whenever you say ikaranta like that you remember one shabdam everywhere every shabda just remember nadi when say ushtri nadi immediately nadyah you should come nadyah can be panchami athava shashti here ushtriyah prashnah so questions of so is shabdami sambandhah tatra so prashnah questions of a camel female camel kashchana ushtri there are some camel सा उष्ट्री तस्याः पुत्राय सह पुत्र्या सह सम्भाषणं करोति ओके अत्र पुत्र्या शब्दः कः विभक्तिः का पुत्र्या मीन्स् वित् तृतीया विभक्ति शब्दः कः पुत्री इकारान्त पुत्री इकारान्त स्त्रीलिङ्गपदं सो पुत्री पुत्र्या सो सः शब्दः कः सः what type of word it is with type of word it's like namah upapada vibhakti upapada vibhakti when like namah when there's namah so always the one is chaturthi same way when saha is there the yogah shabdasya yogah sada tritiya vibhaktyam eva bhavati when you see saha immediately you can without thinking too much you say okay putriya like ramena saha lakshmanena saha sitaya saha so that will be in tritiya vibhakti so sa ushtri kashchana ushtri सा उष्ट्री तस्याः षष्ठी स्त्रीलिङ्गपदं
पुत्र्या सह सम्भाषणं करोति. She is discussing with her daughter. पुत्री पृच्छति. पुत्री पृच्छति, हे मातः किमर्थम् अस्माकं पृष्ठे ककुधानि सन्ति. हे मातः. So पुत्री पृच्छति. कां पृच्छति? पुष्ट्रीं पृच्छति. मातरं पृच्छति. पुष्ट्रीं पृच्छति सम्यक्. मातरं पृच्छति. हे मातः. हे मातः शब्द विभक्तिः का? संबोधन प्रथमा. किमर्थम् अस्माकं पृष्ठे ककुधानि सन्ति? सो पृष्ठे शब्दः कः? इस् लैक् सः. पृष्ठे इस् उपपदविभक्तिः. we learn no उपपदविभक्ति. विना ऋते. So पृष्ठे is उपपदविभक्ति. So when पृष्ठे is there, अस्माकं षष्ठी विभक्ति. We have to link or remember like that. पुरतः, पृष्ठतः, वर्गस्य पुरतः, गृहस्य पृष्ठतः. So अस्माकं our bag ककुधानि सन्ति. Why there is a hump on our back? Is asking. She's asking. Okay. Mata vadati. Jalam. Chayanam. Kartum iti. So chayanam iti. So collect and store. Collect or store. You can say. Jalam to collect the water or to store the water. Kartum iti. Pritchati. अनन्तरं पृच्छति. पुनः पृच्छति. पादाः किमर्थं लोकाकाराः सन्ति? गोलाकाराः सन्ति. पादाः किमर्थं गोलाकाराः सन्ति? Why our feet are round? गोलाकाराः. गोला means round. So गोलाकाराः सन्ति. Why? माता उत्तरं ददाति. वदति. मरुप्रदेशे सुलभतया प्रयाणं कर्तुम् इति. So मरुप्रदेशे like desert, not only desert. Without like marubhumi we say, right? Like I don't know in Tamil. Yeah, marubhumi is correct. That also you can say marubhumi. Dry land. Yes, correct. Marubhumi. Marupradesh. Sulabhataya prayanam. Again, Sulabhataya vibhakti ka? Sulabhataya with ease. Tritiya. Sulabhataya, Ramaya, Sitaya. Okay. Prayanam kartum. Punaha chati. Dirge bhruvau kimartam. What is bhruvau? Listen to sentence. Bhruvor madhye. Bhruvor madhye kim asti? This is bhruvor madhye. So bhruvor is like eyebrow. Bro. So dirge bhruvau kimartam. Why we have a big eyebrows or something? Or lashes or whatever. Yeah. Shabdam. English bro maybe came from this. Yeah. माता वदति. मरुप्रदेशे सिकताः भवन्ति. सिकताः भवन्ति. सिकता इत्युक्ते किम्? like sand. सम्यक्. सिकताः भवन्ति. Sand. चण्डवाते अस्माकं नेत्रे सुरक्षितुं दीर्घे भ्रुवौ इति. चण्डवाते. So सिकति. So मरुप्रदेशे अस्ति. मरुप्रदेशे सिकताः सन्ति. Sand. तत्र मध्ये किं भवति? वातः इत्युक्ते that sandstorm. Very good. So vatah is Chandavada is storm. So that's why storm business. What will happen in storm? So the sands will fly everywhere. It will be roaming around. So it can come into the ice. So, asmakam netre. Why netre?
द्वौ सन्ति इदानीं द्विवचनम्, only two are there, so netre surakshitum dirghe bhruvau. That's why, so we can close and then we can protect ourselves from the storm, sandstorm. Uttam. पुत्री पुत्री मौनेन चिन्तयति. मौनेन विभक्तिः का? मौनं मौनेन तदपि तृतीया भवति. मौनेन, when you say मौनेन, रामेण, फलेन, पुस्तकेन, something, okay. चिन्तयति, she was thinking silently. Anantaram pritchati. After that, after some time, she is asking. Jalam patatu bhavati patatu. Jalam chayanam kartum kukudam asti. Kakudam, not kukudam. Kakudam asti. Sulabhena prayanam kartum padaha golakaraha santi. Samyak. Chandavate netre surakshitum dirghe bruvau tarhi kimartam avam mrigalye swaha. So she that's why she very intelligent question. She asks jalam chayanam kartum kakudam asti. Okay, we have the kakudam, that hump is there to collect or store water. Sulabhena prayanam kartum padaha golakaraha santi. So to walk to travel easily, we got the feet, round feet. Chandavade netre suraksham dirghe bruvau. So okay, now we see asti santi. What should be here? Staha. Brilliant. So Chandavade netre divachanam surakshitam dirgah divachanam bruvau. So why dirghe and bruvau? Bruvau dvau netrau idanim bruvau. Dirghe. Actually, it should be, if I'm not wrong, it should be dirgau bruvau. Oh, dirgau. Because Visheshanam Visheshyam. So Bhruvaha, Bhruvau, Bhruvaha. So Bhruvau, Divachane, Pullinge Divachane Asti. So Dirgaha, Dirgau, Bhruvau. It should be. Maybe some typing mistake when I copied from other source. Okay, so Dirgau, Bhruvau, Staha, Samyak. Tarhi, Kimartam Avam, Mrigalaye, Swaha. Why Swaha? Avam. Avam, Samyak. Avam. Okay. So who are they? Saha tasya mata. Aham avam, like we. Not Saha. Mata, Putricha. Putricha. Avam. So Putri Prichati, Mataram. He Kimartam Avam Mrigalaye Swaha. What's the meaning? Why are we in the zoo? Yeah, so we have the hump to collect the water. We have the feet to travel easily. We have the eyebrows, eyelash, everything to protect. Then still, why are we in the zoo? This is what she asked. So nitihi vartu. Anitihi. Kaushaladini stane shobante. Shobhante. Kaushaladini stane shobhante. So whatever skill you have, whatever the talent you have, but if you are in a wrong place, what is the use of that? So it will only show up, or it will only prominent, or what do you call, you get the proper respect when we are in this right place. So Kaushaladini, Kaushala means skill, or you can say talent, or your whatever intelligence you have. But if you are in a wrong place, it is not actually noticed, it's not respected. So only sthane, sthane means samyak sthane. It should be in the right place, only it will be recognized. Okay, so they are in the
zoo. And what is the use of all this chayanam and what is also golakara, pada, netra, so there's no use. That's what it says. Sammyak bhavatam bhagini. धन्यवादः महोदय Mangalashokam patatu. सर्वे Sarve bhavantu. सर्वे भवन्तु सुखिनः Sukhinaः सर्वे सन्तु सर्वे सन्तु निरामयाः निरामयाः सर्वे ते भद्राणि भद्राणि पश्यन्तु पश्यन्तु मा मा कश्चित् कश्चित् दुःखभाग् दुःखभाग् भवेत् भवेत् ॐ ॐ शान्ति शान्ति शान्तिः शान्तिः हरिः ओं तत्सत् श्रीगुरुभ्यो नमः हरिः ओं सम्यक् तत्र पश्यतु भवन्तु हा लोट् लकारः बहुवचनं सन्तु लोट् लकारः बहुवचनं पश्यन्तु लोट् लकारः बहुवचनं भवेत् यस् विधिलिङ्ग् लकारः भवेत् Did you do विधिलिङ्ग् लकारः? Did we learn विधिलिङ्ग् लकारः? अहं तु सर्वं विस्मृतवती महोदय लिङ्ग अस्तु लकाराणां कार्ये अभ्यासं यदा करणीयम् भवान् अन्य किमपि कक्षाम् आगच्छति इति वदति चेत् अहं तत्सर्वं पठित्वा एव आगच्छामि अस्तु बहु धन्यवादः महोदय बहु अस्तु अस्तु सम्यक् सो अभ्यासं कृपया कुर्वन्तु अस्तु करोतु महोदय अस्तु अस्तु महोदय